ओ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिल शक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते तेषाम् नित्याभियुक्तानाम् योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भाम् शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्ताम् वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः प्रातस्मरणीयाः अस्य प्रभासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्री सोमनाथचरणाः, भगवन्तः पुराणपुरुषोत्तमाः, अस्माकं सद्गुरवः पूज्याः गुरवः, तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थपरायणाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य परमया दयया विभोर्वात्सल्येन च अद्य पुनरेकवारमस्माभिः परमपावनेऽस्मिन् श्रावणे मासे कृष्णपक्षे अमावास्यायां गुरुवासरे एतदनुसारं सेप्टेम्बर् मासस्य 14 दिनाङ्के 23-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अवसरः सम्प्राप्तः। इदमस्ति अस्माकं समेषां परमं सौभाग्यम्। अत्रावसरे भवत्सु विराजमानं परमात्मानं नत्वा भवतां सर्वेषां स्वागतं च कृत्वा मङ्गलाचरणपूर्वकम् एतस्य मङ्गलग्रन्थस्य वयमाश्रयं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। अत्र भगवत्पादाः स्वशिष्यस्य प्रश्नप्रशंसां कृत्वा वदन्ति, सर्वे येनानुभूयन्ते यस्वयं नानुभूयते तमात्मानं वेदितारं विद्धि बुद्ध्या सुसूक्ष्मया। तर्हि अस्माकं विषयः अस्ति अत्र सूक्ष्मा बुद्धिः का। तया सूक्ष्मया बुद्ध्या एव आत्मानं ज्ञातुं वेत्तुं च शक्यते। तर्हि या बुद्धि विषयाभिमुखिनी नास्ति वा विषयाभिमुखी नास्ति वा विषयाभिमुखा नास्ति, एवं च प्रतिदिनं या बुद्धिः संसारं प्रति न धावति, तथा च इच्छायाः अपेक्षायाः यत्र स्थानं यस्यां बुद्ध्यां नास्ति, तादृशी बुद्धिः सूक्ष्मा बुद्धिः। या बुद्धिः भगवत्परायणा भवति सा बुद्धिः सूक्ष्मा बुद्धिः। या बुद्धिः संसारपरायणा भवति, प्रपञ्चपरायणा भवति, कलहपरायणा भवति, सा स्थूला बुद्धिः। आजीवनं यस्य बुद्धिः राज्यपरायणा आसीत् तादृशः
पितामहः भीष्मः अंतकाले भगवन्तं स्मरति एवं च कथयति इति मतिरूपकल्पिता वितृष्णा भगवति सात्वत पुंगवे विभुम्नि। वितृष्णा मति विगता तृष्णा यस्याः वा यस्यां तादृशी मति अद्य अहं समर्पयामि तर्हि सा वर्तते सूक्ष्मा बुद्धिः। अत्र भगवत्पादाः अपि इदं स्पष्टं कर्तुं वदन्ति संसारं प्रति विषयान् प्रति या बुद्धिः न धावति न गच्छति न विचारयति तादृशी बुद्धिः सूक्ष्मा बुद्धिः अस्ति। यस्यां बुद्ध्याम् अपेक्षाः आकांक्षाः अभिलाषाः इच्छाः न सन्ति तादृशी बुद्धिः सूक्ष्मा बुद्धिः। एवं च तया सूक्ष्म बुद्ध्या एव इदं कार्यं भवितुमर्हति। इदं कार्यं नाम आत्मानं ज्ञातुं शक्यते। तर्हि प्रश्नः भवति बुद्धिः सूक्ष्मा कर्तव्या अस्ति चेत् किं कर्तुं शक्यते? शास्त्रं श्रुत्वा प्रायः अस्माकं मतिः शास्त्रप्रवृत्ता भवितुम् इच्छति। तर्हि तदर्थम् अस्ति कश्चित् उपायः अस्ति। यदि मनुष्यः स्थूलबुद्ध्याः सूक्ष्मबुद्धिं प्रति जिगमिषति चेत् तेन किं कर्तव्यम्? सः किं कर्तुं शक्नोति? कश्चित् धनवान् भवितुम् इच्छति चेत् यथा कथमपि विविधान् उपायान् आश्रित्य सः धनवान् भवति। तद्वत् कश्चित् मतिमान् भवितुम् इच्छति चेत् अस्ति कश्चित् उपायः? आम्, अस्ति उपायः। कः उपायः? यदि अस्मासु कश्चित् विचारयति यद् ममापि बुद्धिः सूक्ष्मा भवेत्, अहमपि आत्मानं ज्ञातुम् इच्छामि, तर्हि तदर्थम् एकः उपायः अस्ति। कुत्रचित् एकस्मिन् स्थाने पूर्णतया समर्पित भावः, शरणागत बुद्धिः। या बुद्धिः अर्जुनस्य आसीत्, पश्चात् सः एतत् तत्त्वं ज्ञातुं प्रवृत्तः जातः। शिष्यस्तेऽहं शाधिमां त्वां प्रपन्नम् इति अर्जुनस्य यद् वचनमस्ति, तेन एकेन वचनेन एव अर्जुनः अग्रे गत्वा करिष्ये वचनं तव इति वदति। शरणागत बुद्धिः भवति चेत् बुद्धिः सूक्ष्मा भवति। आदौ विचारः कर्तव्यः भवति, तदर्थं कार्यं कर्तव्यं भवति यत् कुत्रचित् मम शरणागतिः भवतु। यस्य मनुष्यस्य शरणागतिः नास्ति, पुनश्च पूर्णा शरणागतिः नास्ति, तस्य कदापि बुद्धिः सूक्ष्मा न भवति। अतः इदम् एकं सोपानं वर्तते। अयम् एकः उपायः अस्ति यद् मनुष्यः सूक्ष्मां बुद्धिं कर्तुम् इच्छति वा तस्य सूक्ष्मा बुद्धिः भवेदिति इच्छति चेत् एकः उपायः अस्ति शरणागत मतिः, शरणागत बुद्धिः, शरणागतिः। भगवान् कथयति मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। भगवद्गीतायां 12 अध्याये भगवान् वदति। तर्हि एकं तु समर्पणं कर्तव्यं भवति। बलिना अपि सर्वस्वं समर्पितम् इति कृत्वा परमात्मना तस्य मस्तके स्वचरणः स्थापितः। एकः अस्ति कालीय नागः, द्वितीयः अस्ति बलिः। एतौ द्वौ तादृशौ स्तः
परम सौभाग्येन परमात्मनः चरणः तत्र पतितः वा स्थापितः। श्रीमद्भागवत महापुराणे दशमस्कन्धे पूर्वार्धे गोपीगीते गोप्यः अपि एतादृशीं प्रार्थनां कुर्वन्त्यः सन्ति वा कुर्वन्ति। कृणकृचेषु नः कृन्दिरुच्छयम् चरणपङ्कजं शन्तमं च ते। तर्हि तत्रापि भावः तादृशः अस्ति। कस्यचित् महापुरुषस्य आश्रयः स्वीकृतः अस्ति, शरणागतिः स्वीकृता अस्ति चेत् तत्र एका बुद्धिः शुद्धा भवति, सूक्ष्मा भवति। अतः प्रथमः उपायः दर्शितः वर्तते समर्पण भावः वा शरणागत बुद्धिः। अस्माभिः विचारः कर्तव्यः, कुत्र अस्ति मम समर्पणं, कुत्र अस्ति मम शरणागतिः, शरणागत वत्सलः कः। तर्हि एतस्य प्रश्नस्य उत्तरं यदि लभ्यते चेत् अस्माकं बुद्धिः सूक्ष्मा अस्ति वा भविष्यति इति अस्माभिः निर्णयः कर्तव्यः। अतः एकः उपायः दर्शितः वर्तते समर्पण बुद्धिः शरणागत बुद्धिः। द्वितीयः उपायः दर्शितः अस्ति यदि बुद्धिः सूक्ष्मा भवेत् तदर्थं किं कर्तव्यं, तर्हि निष्काम भावेन कर्म कर्तव्यम्। निष्काम भावेन कर्म भवति चेदपि बुद्धिः सूक्ष्मा भवति। अस्माकं शास्त्रेषु उक्तं वर्तते, कर्मकाण्ड परम्परायामपि उक्तमस्ति। किम् उक्तमस्ति, कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अहं सर्व मनुष्यः यत्किमपि करोति तद् यदि परस्मै करोति, स्वस्मै करोति चेत् स्वार्थः, परस्मै करोति चेत् परमार्थः। स्वस्मै कर्तव्यं किन्तु स्व आत्मकल्याणाय किमपि भवति चेत् स्वस्मै, नान्यथा अन्यस्य हितं विचार्यते, अन्यस्मिन् परोपकारः क्रियते चेत् आत्मकल्याणं भवत्येव, किन्तु निष्काम भावेन यदि कर्म कृतं चेदपि बुद्धिः सूक्ष्मा भवति। प्रथमः उपायः अस्ति समर्पण भावः वा शरणागतिः। द्वितीयः उपायः अस्ति निष्काम भावेन कर्म यात्रा। निष्काम भावेन अस्माभिः विचारः कर्तव्यः, दिवसे विचारः कर्तव्यः। प्रातः उत्थाय रात्रौ शयनं यावत् अस्माभिः यद् क्रियते तत्र तासु क्रियासु का क्रिया तादृशी आसीत्, या क्रिया निष्काम भावेन कृता आसीत् इति विचारः कर्तव्यः। एकमपि कार्यम्, एकमपि कर्म दिवसे एकवारमपि तादृशं भवति यस्मिन् कर्मणि अस्माकं स्वार्थः न स्यात्। निष्काम भावेन अर्थात् एतस्य कर्मणः फलं नेच्छामि किन्तु अहं निष्काम भावेन कर्म करोमि। अनया बुद्ध्या यदि अस्माभिः कार्यं विहितमस्ति चेत् तत्कर्म अग्रे गत्वा बुद्धिं सूक्ष्मां करोति, बुद्धिं सूक्ष्मां करोति। सूक्ष्मा बुद्धिः भवति चेदेव आत्मतत्त्वं ज्ञातुं शक्यते इति भगवत्पादाः सश्रद्धं सविश्वासं वदन्ति, कथयन्ति च। निष्काम भावेन कर्म कर्तव्यम्। तेन किं भविष्यति, तेन हृदि इच्छानां क्षयः भविष्यति। शनैः शनैः इच्छानां क्षयः भविष्यति। तर्हि अत्र द्वौ उपायौ महापुरुषैः तादृशौ कल्पितौ स्तः। एका वर्तते शरणागत बुद्धिः, द्वितीयं च कथनमस्ति निष्काम भावेन कर्म यात्रा। आभ्यां द्वाभ्यां कर्मभ्याम् एव इदं भवितुम् अर्हति। यदा बुद्धिः शुद्धा भवति, यदा बुद्धिः सूक्ष्मा भवति तदानीमेव तत्त्वं ज्ञातुं शक्यते, तत्त्वं ज्ञातुं शक्यते। यथा पृथिव्यां स्थेयमस्ति, पृथिव्यां निवासः कर्तव्यः अस्ति चेदत्र निवासाय एकं वातावरणं निश्चितमस्ति। यदि एतादृशं वातावरणमस्ति इति कृत्वा वयमत्र स्थातुं प्रभवामः। किन्तु यदि वयम् आकाशमार्गेण ऊर्ध्वं गच्छामः चेत् तत्रापि वायुग्रहणविषये केचन भिन्ननियमाः भवन्ति। अस्माभिः तदनुगुणं तत्र
व्यवस्थापनं कृत्वा गन्तव्यं भवति चेदेव तत्र निवासाय व्यवस्था भवितुमर्हति। यथा चन्द्रयानं तत्र कश्चित् जनः गच्छति चेत् तत्र यद् वातावरणमस्ति तस्मिन् वातावरणे स्थातुम् अस्माकं शरीरे किमपि परिवर्तनम् आवश्यकमस्ति चेत् तत् परिवर्तनं कृत्वैव तत्र स्थातुं शक्यते, नान्यथा स्थातुं न शक्यते। तद्वत् आत्मतत्त्वं ज्ञेयमस्ति चेत् तदर्थं बुद्धिः भिन्ना वर्तते, किन्तु यदि संसारस्य ज्ञानम् अपेक्षितमस्ति चेत् तदर्थं बुद्धिः भिन्ना अस्ति। तर्हि अत्र इदं कथनमस्ति यत् तत्त्वं ज्ञेयमस्ति चेत् बुद्धिः सूक्ष्मा भवतु, बुद्धिः शुद्धा भवतु। शुद्धभावः प्रभौ स्थाप्यो न चातुर्यं प्रयोजकम् अंतर्यामी समस्तानां भावं जानाति मानसम्। श्रीमद्भागवत महापुराणे दशमस्कन्धे पूर्वार्धे यदा भगवान् बालमुकुन्दः गोकुलं त्यक्त्वा वृन्दावनं त्यक्त्वा व्रजं त्यक्त्वा मथुराम् आगच्छति तस्मिन् समये त्रयः तत्र मिलन्ति, किन्तु तेषु त्रिषु एका वर्तते कुब्जा, यस्याः नाम अस्ति त्रिवक्रा। कंसस्य दासी वर्तते, प्रतिदिनं चन्दनलेपं सिद्धं कृत्वा कंसाय ददाति। एकवारं साक्षात् भगवान् मिलति मार्गे एवं च कथयति यदिदं चन्दनम् अहम् इच्छामि। सा वदति भवते एव इदं चन्दनं वर्तते। भगवान् प्रसन्नः भवति, चन्दनं स्वीकृत्य तस्याः एव कपोले चन्दनलेपं लेपयति। सा त्रिवक्रा उत्तमां स्थितिं प्राप्नोति, रूपवती भवति इति न, स्वरूपवती भवति। कुब्जायाः किमु नाम रूपमधिकं किं तत् सुदाम्नो धनम् इति प्रसिद्धं पद्यं वर्तते। किन्तु यदि सूक्ष्मा बुद्धिः अस्ति, शुद्धा बुद्धिः अस्ति एव चेदेव तस्मिन् समये साक्षात् तद् ज्ञातुं शक्यते यदिदानीं मया इदम् अत्र एतस्मै समर्पणीयं वर्तते, नान्यथा मार्गे रजकः अपि मिलितः। भगवता उक्तम् अहं वस्त्रम् इच्छामि, वस्त्रं ददातु। सः कथयति न न, याचकानां इयं भूमिः नास्ति, कुतः भवन्तः समायातः, किमर्थं याचना, अत्र भवतां कः अधिकारः वस्त्रग्रहणे। एवं प्रकारेण प्रलपति। भगवान् क्रुद्धः भवति, चपेटिकां दत्त्वा मोचयति। भगवत्कर्मणि तु शुद्धा बुद्धिः आवश्यकी वर्तते। भगवत्कर्मणि साक्षात् भगवान् सन्मुखे स्थितः अस्ति। अस्माभिः कर्मकाण्डे वस्त्रोपवस्त्रं समर्पयामि इति उच्यते, किन्तु तत्र मथुरां प्राप्य कश्चिदेकः रजकः ततः निर्गच्छति। एवं च भगवान् कथयति अहं वस्त्रम् इच्छामि चेत् सा कथयति न, वस्त्रमपि न, उपवस्त्रमपि न, किमपि न दीयते। मलिना बुद्धिः, स्थूला बुद्धिः। किन्तु सा त्रिवक्रा वदति चन्दनं लेपयितुं शक्यते, गृह्यतां, भवतेव अस्ति, भवतामेव अस्ति। त्याग बुद्धिः, समर्पण बुद्धिः, शरणागत बुद्धिः एव सूक्ष्मा बुद्धिः अस्ति। तेन त्यक्तेन भुञ्जीथा मा गृधः कस्यचित् धनम् इत्यत्रापि त्यागेन एतद् आगच्छति, समर्पणेन आगच्छति, शरणागत भावेन इदम् आगच्छति, निष्काम भावेन कर्मयात्रा चलति चेत् इदम् आगच्छति। तदर्थम् अत्र उक्तं यत् यदा मनुष्यस्य बुद्धिः सूक्ष्मा भवति चेदेव सा सूक्ष्मा बुद्धिः तत्तत्त्वं जानाति। तेन तत्त्वेन एव भगवत्तत्त्वप्राप्तिः न अपितु आत्मतत्त्वप्राप्तिः भवति। एवं प्रकारेण अत्र भगवत्पादैः उक्तं ततः अग्रे ते कथयन्ति तत्साक्षिकं भवेत् तत्तद् यद्यदेन अनुभूयते कस्याप्यननुभूतार्थे साक्षित्वं नोपयुज्यते। एवं प्रकारेण श्लोकः वर्तते। तत्साक्षिकं भवेत् तत् यत् येन अनुभूयते कस्य अपि अननुभूतार्थे साक्षित्वं न
उपयुज्यते। अत्र उपयुज्यते इति क्रियापदं वर्तते। न उपयुज्यते एतत् भवितुं नार्हति। तर्हि किं भवितुं नार्हति? तर्हि येन कारणेन वयं वस्तु पश्यामः, येन कारणेन वयम् अनुभवं कुर्मः, स एव साक्षी। वस्तूनां साक्षी, अनुभवानां साक्षी। बहु महत्वपूर्णः शब्दः वर्तते अस्माकं परम्परायां, साक्षी शब्दः, साक्षी भावः। औदासीन्यम्, उदासीनता, कूटस्थता, तटस्थता, एतादृशाः शब्दाः सन्ति, किन्तु तत्र महत्वपूर्णः शब्दः वर्तते साक्षीभावः। साक्षीभावेन कश्चित् पश्यति, समये समये महापुरुषाः कथयन्ति, शास्त्राणि च कथयन्ति, समये समये अस्माभिः स्वदर्शनमपि कर्तव्यं भवति। स्वदर्शनं नाम इदानीं मम इन्द्रियाणि किं कुर्वन्ति, इदानीं मम मनः कुत्र अस्ति, इदानीं मम बुद्धिः किं विचारयति। यदि वयं स्वस्मिन् न भवामः चेत् क्रियाकलापः भवति, किन्तु यतो यतो निश्चरति मनश्चञ्चलमस्थिरं, तत्र भगवता भगवद्गीतायां यदुक्तं यत् समये समये मनुष्येण तद् द्रष्टव्यं विचारणीयं भवति, यदिदानीं मम मनः कुत्र अस्ति। एवमेव अस्माकं दिनचर्या चलति, साहजिकतया सर्वं कुर्मः चेत् मनः कुत्रचित् गच्छति, जिह्वा किमपि वदति, बुद्ध्या विचाराः भवन्ति, एतादृशं सर्वं भवति। किन्तु शास्त्रस्य नियमः वर्तते, मनः चञ्चलमस्ति इति सत्यं, किन्तु वारं वारं दिवसे स्वमनसः अवलोकनं यदि वयं कुर्मः, पश्चात् मनः स्व इच्छया न कुत्रापि गच्छति। कारणं सः जानाति अयं मां पश्यति, कुत्रचिदपि अहं गच्छामि पुनः मां स्मरति, एवं चाह्वयति इति कृत्वा अत्र भगवद्गीतायां भगवता उक्तं यतो यतो निश्चरति मनश्चञ्चलमस्थिरं तत्तदेवावगच्छत्वं। तत्र भगवद्गीतायां भगवान् वदति यथा यथा यत्र यत्र मनः गच्छति तथा तथा तत्र तत्र अस्माभिः गन्तव्यम्। एवं च द्रष्टव्यम्। इदानीं किं करोति, यथा गृहे कश्चिदेकः शिशुः अस्ति वा बालकः अस्ति, कर्मणि क्रीडायां प्रवृत्तः सः बालः, मध्ये मध्ये माता पश्यति यदिदानीं सः किं करोति, इदानीं किं करोति, पश्चात् बालकः जानाति मम माता वारं वारं मां पश्यति इति कृत्वा मृदुभक्षणं कर्तुं न शक्यते। एवं च अन्यत् किमपि बाल्यसहज प्रक्रियया यद् भवति तद् न भविष्यति, कारणं सा मां पश्यति। तद्वत् वारं वारं यदि अस्माभिः मनसः दर्शनं क्रियते, अवलोकनं क्रियते चेत् मनः पुनः चाञ्चल्यं न स्वीकरोति, पश्चात् शनैः शनैः स्थिरं भवति। मनसः स्वभावः अधिकाधिक अस्माकं दृष्टिः यदि मनसि वर्तते चेत् मनः चाञ्चल्यं नानुभवति, किन्तु मनसि अस्माकं दृष्टिः एव नास्ति, मनः मनसः कार्यं करोतु, बुद्धिः बुद्ध्याः कार्यं करोतु, एवं प्रकारेण यदि अस्माभिः स्वातन्त्र्यं दीयते चेत् मनः कदापि स्थिरं न भवति, सदैव चञ्चलं भवति वा उत्तरोत्तरम् अधिकं चाञ्चल्यं प्राप्नोति। किन्तु अस्माभिः विचारः कर्तव्यः भवति, दर्शनं कर्तव्यमस्ति तस्य मनसः, यत् किं करोति, कुत्र गच्छति, बुद्धिः कुत्र विचारयति, किं विचारयति। एवं प्रकारेण अत्र उक्तं वर्तते यत् तर्हि साक्षीभावेन एतत् सर्वम् अस्माभिः द्रष्टव्यमस्ति। आत्मा सर्वं साक्षीभावेन पश्यति, किन्तु आत्मा पश्यति एतादृशी दृष्टिः अस्माकम् अस्ति वा न इति अस्माभिः विचारः कर्तव्यः। अहं मां पश्यामि, अहं मम मनः पश्यामि, पश्यति एव, आत्मा पश्यति, साक्षीभावेन पश्यति, किन्तु पश्यति वा न पश्यति इति अस्माभिः एकवारं द्रष्टव्यं भवति, अनुभवः कर्तव्यः भवति। अहं मां पश्यामि।
कश्चित् मनुष्यः पाठं करोति, पाठावसरे जिह्वा पाठपरायणा भवति, किन्तु मनः कुत्रचित् विचरति। तथा न, अहं वाण्या यद् वदामि तस्मिन् समये मम मनः अपि तत्रैव उपविशति, एवं च रटनाभ्यासं करोति। अर्थात् यत्र बुद्धिः अस्ति तत्र मनः, यत्र मनः अस्ति तत्र बुद्धिः इत्यनयोः संसर्गः चलति। एवं च तस्मिन् समये अस्माभिः साक्षिभावेन यदि पूर्णतया किमपि अवलोक्यते चेदेव मनः स्थिरं भवति, बुद्धिः शुद्धा भवति। अतः बहु महत्वपूर्णः शब्दः वर्तते तत्साक्षिकम् इत्यस्य श्लोकस्य शब्दः अस्ति। तत् साक्षिकम्, साक्षिकम् अस्ति। अत्र एतस्य क्रियाकलापस्य अयं साक्षी अस्ति, साक्षिभावेन पश्यति। किन्तु भगवत्पादाः कथयन्ति साक्षिभावेन मनुष्यः आदीनं साक्षिभावे स्थातुं न शक्नोति। आदीनं प्रातःकालादारभ्य रात्रिं यावत् न कोऽपि मनुष्यः साक्षिभावेन स्थातुं शक्नोति। मध्ये मध्ये साक्षिभावः आगच्छति, तत् सत्यं। तदपि सः जागरूकः अस्ति, जागृतः अस्ति, एवं च एतस्मिन् विषये विचारयति चेदेव भवितुमर्हति, नान्यथा शक्यं नास्ति। यद् आदीनं साक्षिभावः भवेत्, प्रतिक्षणं साक्षिभावः भवेत्, न भवति। तर्हि कस्याप्यननुभूतार्थे साक्षित्वं नोपयुज्यते। साक्षिभावेनापि सदा सर्वदा स्थातुं न उपयुज्यते, न शक्यते। तर्हि साक्षित्वमपि अत्र कदाचित् अयोग्यं प्रतीयते इति यदि शिष्यः विचारयति, एतत् सर्वं श्रुत्वा भगवत्पादाः यद् वदन्ति, शिष्यः विचारयति यद् इतः परं मया साक्षिभावेन स्थातव्यं, चैतन्यभावे स्थातव्यं चेत् तदर्थं किम्? कर्मकाण्डे अपि साक्षिभावः आगच्छति। न्यायालये अपि कश्चित् साक्षी भवति। न्यायं कर्तुं स्वयं न्यायाधीशः विचारयति यत् कश्चित् साक्षी आगच्छेत्, एवं च वदेत् यद् अहं साक्षी अस्मि, एतत् कथनम् एवं प्रकारेण वर्तते। कर्मकाण्डे अपि दीपनारायणः कर्मणः साक्षी अस्ति, सूर्यनारायणः कर्मणः साक्षी अस्ति, विद्वान् ब्राह्मणः यः कर्म कर्तुम् आगतः सः अपि एतस्य कर्मणः साक्षी अस्ति, स्वयं यजमानः साक्षी अस्ति। यदि पूर्णतया कर्मकाण्डे स्थित्वा एव विधिपूर्वकं भगवत्पूजनं करोति चेत् साक्षी अस्ति। अन्ये ये सम्बन्धिनः आहूताः सन्ति ते सर्वेपि पश्येयुः, एवं च वदेयुः यद् अनेन धर्ममार्गेणापि उत्तमतया धनव्ययः कृतः, तर्हि ते साक्षिणः न सन्ति। अस्माकं पूर्वजैः ऋषिभिः मुनिभिः कीदृशी व्यवस्था कल्पिता यत् कर्मसाक्षिरूपेण सूर्यनारायणः दीपनारायणः सर्वादौ द्वौ एव स्थापितौ साक्षिणौ। साक्षिन् शब्द अस्ति, साक्षी साक्षिणौ साक्षिणः, करि करिणौ करिणः। तर्हि अत्रापि तावत्कालपर्यन्तमेव साक्षिरूपेण स्थातुं शक्यते यावत्कालपर्यन्तम् अनुभवाः भवन्ति। अयम् अनुभवः जातः यस्य कस्यापि मनुष्यस्य जीवने यादृशः तादृशः यः कोऽपि अनुभवः भवति, किन्तु सः अनुभवः चिरन्तनः तदानीमेव भवति अनुभवावसरे सः तत्रैव उपस्थितः भवति चेदेव साक्षिभावेन। कश्चित् पश्यति, कश्चित् शृणोति, किन्तु यद् दृश्यम् अस्माकं चेतसि स्थिरं जातं, यत् श्रवणम् अस्माकं चेतसि स्थिरं जातं, तस्य अर्थः भवति तस्मिन् समये सः तत्रैव आसीत्। वयं विचारपरायणाः भवामः, एवं च अस्माकं कोशात् कश्चित् जनः किमपि निष्कास्य गच्छति, पश्चात् ज्ञानं भवति,
कश्चित् जनः विचारयति अहम् अत्रैव उपविष्टः आसन्, मम पार्श्वे एव मम दूरभाष यन्त्रमासीत्, किन्तु इदानीं कुत्र गतं तद् न जाने। कश्चित् गृहीत्वा गतः, पश्चात् ज्ञानं भवति, किन्तु यदा यन्त्रं समीपे एव अस्ति, पूर्णतया सः तत्र उपस्थितः नास्ति इति कृत्वा कश्चित् जनः कदाचित् नीत्वा गच्छति। किन्तु यदि जागृतः अस्ति, संस्कृत भाषायाम् एकं सुभाषितं वर्तते, पठतो नास्ति मूर्खत्वं, जपतो नास्ति पातकं, मौनिनः कलहो नास्ति, जाग्रतो नास्ति वै भयम्। यः सदा सर्वदा विविधान् ग्रन्थान् पठति सः कदापि मूर्खः न भवति। यः पठति सः मूर्खः न भवति। किमपि किमपि प्रतिक्षणं प्रतिदिनं पठति, मूर्खः न भवति। पठतो नास्ति मूर्खत्वं, जपतो नास्ति पातकं। समये समये इष्टमन्त्रस्य यदि जपान् करोति चेत् सः जनः कदापि पातकी न भवति, पापी न भवति, पापं न स्पृशति। जपतो नास्ति पातकं, मौनिनः कलहो नास्ति, सदा सर्वदा मौन अवस्थायामेव तिष्ठति, तस्य कदापि केनापि सह कलहः न भवति। यथा कूर्मः, सिंहः युद्धं करोति कच्छपेन सह, कूर्मेण सह, किन्तु कूर्मः मौनं धृत्वा सर्वाण्यपि अंगानि स्वीकृत्य तिष्ठति, पश्चात् सः प्रतिक्रियां न करोति इति कृत्वा तस्मिन् युद्धे स्वयं सिंहः अपि पराजितः भवति। एवं च अयं कूर्मः विजयं प्राप्नोति। कारणं किं? मौन कूर्मोऽङ्गानिव सर्वशः। तर्हि अत्रापि उक्तं वर्तते यद् मनुष्यः यस्मिन् समये यत् शृणोति, मौनिनः कलहो नास्ति, जाग्रतो नास्ति वै भयम्। यः प्रतिक्षणं जागृतः भवति कदापि भयं नानुभवति। यत्किमपि पश्यति, यत्किमपि शृणोति, अनुभवः भवति। एवं च स च अनुभवः चिरन्तनः भवति, बहु दीर्घकालं यावत् अस्माकं चेतसि स्थिरः भवति चेत् तस्य अर्थः भवति सः साक्षिभावेन तस्मिन् समये तत्रैव आसीत्, साक्षिभावेन सः तत्रैव आसीत् इति कृत्वा तत् स्थिरं। नान्यथा बाल्यावस्थायाः आरभ्य अद्यावधि अस्माकं जीवने नैकाः क्रियाः समभवन्, बह्व्यः क्रियाः जाताः, किन्तु तासां सर्वासां क्रियाणां प्रभावः अनुभवः इदानीं न स्मर्यते, सर्वं नास्ति उपस्थितं, किन्तु यद्यद् उपस्थितम् अस्ति तस्य तस्य कारणमस्ति। तस्मिन् समये वयं साक्षिभावे आस्म इति कृत्वा इदं स्मर्यते। अतः आत्मा साक्षी अस्ति, एतदपि पूर्णतया वक्तुं न शक्यते। इदं कथनमपि पूर्णतया सत्यं नास्ति यद् आत्मा साक्षी अस्ति। आत्मनः अपि साक्षी कश्चित् अस्ति। अतः जगति एकः अनुभवः भवति संसारस्य, नाम बाह्यजगतः, एकः अनुभवः भवति आभ्यन्तरितजगतः। द्विविधौ अनुभवौ भवतः। एकः अनुभवः भवति बाह्यजगति, द्वितीयः अनुभवः भवति आभ्यन्तरजगति। बाह्यजगति भवति सः एव अनुभवः अस्ति, आभ्यन्तरजगति भवति स तु अनुभवः नास्ति, सा तु अनुभूतिः अस्ति। बहु महत्वपूर्ण शब्दः अस्ति अनुभूतिः इति। वयं तु स्वाभाविकतया वदामः, किन्तु अनुभवः पुल्लिंग शब्दः, अनुभूतिः स्त्रीलिंग शब्दः, किन्तु महान् भेदः। क्व अनुभवः क्व च अनुभूतिः। अत्र अस्माभिः इदं ज्ञेयमस्ति यत् बाह्यजगतः याः क्रियाः, घटनाः, प्रसङ्गाः च ये सन्ति, तत्र
साक्षित्वं नानिवार्यम्, तत्र साक्षित्वं नानिवार्यम्। भवतु अनुभवाधारेणैव अग्रे गत्वा ते अनुभवाः एव अनुभूतिरूपेण भविष्यन्ति इति सत्यम्, किन्तु सर्वाः अपि घटनाः व्यपगताः भवन्ति, अर्थात् संसारः निर्मूलः भवति, पश्चात् एव अनुभूतेः कक्षायाः प्रारम्भो भवति इति शास्त्राणां डिम्डिम् घोषः। शास्त्राणि वदन्ति सत्यरूपेण, विशुद्धरूपेण, शाश्वतरूपेण, सनातनरूपेण यदेकं कार्यम् अवशिष्टमस्ति तत् कार्यं भवति अनेन एकेन साक्षिणा। केवलं ज्ञानं प्राप्तव्यमस्ति, अर्धघटिकात्मकं वा ततः किञ्चिदधिकं यदिदं व्याख्यानमस्ति तर्हि एतस्मिन् व्याख्याने अपि पूर्णतया अस्माकम् उपस्थितिः प्रतिक्षणं न भवति। प्रतिक्षणं न भवति। प्रतिक्षणं भवति चेत् अर्धघटिकात्मकः वा ततोप्यधिकः कश्चित् कालः पूर्णः भवति, पुनः तत्र किं किं चिन्तनमासीत् तस्मिन् चिन्तने अस्माकं चिन्तनं वा चित्तं न भवति। कारणं मनः अस्ति सत्यं, किन्तु साक्षीभावः मध्ये मध्ये खण्डितः भवति इति अत्र कथनस्य बीजं वर्तते। अखण्डिततया साक्षीभावः स्थिरः भवेत्। भगवद्गीतायां भगवता उक्तं वर्तते, यथा दीपनिवातस्थो नेङ्गते सोपमः स्मृतः। यथा एकं स्थानं तादृशम् अस्ति यस्मिन् स्थाने वायुः अधिकमात्रायां न प्रवहति, तत्र कश्चित् एकः अस्माभिः यदि दीपः प्रज्वालितः चेत् दीपस्य ज्योतिः यथा अखण्डिततया उपरि ऊर्ध्वं च गच्छति, तद्वत् यया सूक्ष्म बुद्ध्या अखण्डिततया अस्माकं चिन्तनम् ऊर्ध्वं गच्छेत् चेत् सा अनुभूतिः भवति, तत्र च पुनः साक्षित्वं भवति। अत्र मनुष्यः बाह्यजगति यान् अनुभवान् करोति तान् अनुभवान् अपि स्मरति, पश्चात् कथयति साक्षीभावेन मया ते सर्वेपि अनुभवाः कृताः। काश्चन घटनाः तादृश्यः भवन्ति यत्र सत्यत्वं भवति, किन्तु काश्चन घटनाः तादृश्यः अपि भवन्ति यत्र किमपि सत्यत्वमेव नास्ति, मालिन्यमस्ति, मिथ्या अस्ति, प्रपञ्चः अस्ति, कलहः अस्ति, यत्र स्थित्वा कालयापनं च कृत्वा तत्र च साक्षीभावः अपि नानिवार्यः। तासु घटनासु याभ्यः घटनाभ्यः अस्माकम् आत्मकल्याणं नास्ति, तासां घटनानां संस्मरणेन कः साक्षीभावः स्थिरः भवति वा तेन साक्षीभावेन कः लाभः। अतः उक्तं वर्तते यद् आभ्यन्तरजगति यदि एतादृशं किमपि भवति एवं च तत्र साक्षीभावेन अवलोक्यते यदहम् उपविष्टोऽस्मि वा उपविष्टास्मि। भागवत महापुराणे यथा उक्तं जितासनो जितश्वासो जितसंगो जितेन्द्रियः, तर्हि अत्र एतज्जितम् इति कदा वक्तुं शक्यते? तस्मिन् समये तत्रैव उपस्थितिः अस्ति, एवं च अस्माकम् उपस्थित्याम् एव तज्जितं चेत् जितासनं मया आसनं जितं कदा ज्ञातुं शक्यते? यदा अहम् आसनं करोमि मम सर्वाः अपि चित्तवृत्तयः तस्मिन् समये आसने एव सन्ति, पश्चात् अधिककालं यावत् दीर्घकालं यावत् एकस्याम् अवस्थायाम् एव स्थित्वा आसनसिद्धिः सम्प्राप्ता चेदेव वक्तुं शक्यते। कश्चित् मनुष्यः विचारपरायणः भवति चेत् उपवेशन प्रक्रियायां वारं वारं परिवर्तनम् आगच्छति, सोऽपि न जानाति यद् मया अत्र वारं वारं मुद्रा परिवर्तिता उपवेशनस्य आसनस्य।
कदाचित् प्रौढपादेन उपविशति, कदाचित् सुखासनेन, कदाचित् पद्मासनेन, कति आसनानि परिवर्तितानि इति सः स्वयं न जानाति, कारणं तस्य चित्तवृत्तिः कुत्रचिदन्यत्र अस्ति। किन्तु न, अहम् एकस्यामेव अवस्थायां स्थितोऽस्मि, एका एव मुद्रा वर्तते, एका एव स्थितिः अस्ति, पुनः तां स्थितिम् अहं पूर्णसाक्षी भावेन पश्यामि चेदेव सः अग्रे गत्वा वक्तुं शक्नोति यत् जितासनः। आसनं जितं येन सः जितासनः, जितश्वासः, श्वासः जितः येन सः जितश्वासः, जितसंगः, संगः जितः येन सः जितसंगः, जितानि इन्द्रियाणि येन सः जितेन्द्रियम् वा जितेन्द्रियाणि वा जितेन्द्रियः। एवं प्रकारेण तस्मिन् तस्मिन् समये यदि तस्य तस्य तत्र तत्र उपस्थितिः अस्ति चेदेव इदं वक्तुं शक्यते, नान्यथा एतत् शक्यं नास्ति। तत्र उपस्थितिः आवश्यकी वर्तते, तत्र साक्षीभावः आवश्यकः अस्ति। कः किं करोति, कुत्र गच्छति, किं खादति, किं वदति, कैः सह सम्पर्कं स्थापयति, तत्र प्रवृत्तिः अस्ति बाह्य जगति। एवं च सः वदति अहं साक्षीभावेन पश्यामि कः कुत्र गच्छति, केन सह तस्य मेलनं भवति, केन प्रकारेण सः निवसति, कियत् धनम् अर्जयति, कियच्च तत्र व्ययं करोति, एतत् सर्वं साक्षीभावेन द्रष्टुम् आवश्यकता नास्ति। एतादृशी चर्चा अत्र भगवत्पादैः कृता वर्तते। तर्हि शुद्ध बुद्धिः भवति, सूक्ष्मा बुद्धिः भवति चेदेव इदं भवितुमर्हति इति अस्माभिः अनेन श्लोकेन किञ्चित् ज्ञातुं प्रयत्नः कृतः वर्तते। इतोपि अग्रे कदाचित् सूक्ष्म बुद्धि विषये, शुद्ध बुद्धि विषये, साक्षीभाव विषये भगवत्पादैः किमपि उक्तं स्यात् चेत् तस्मिन् विषये वयं चर्चां विधास्यामः। अद्य एतावदलं। भवतां पुनः एकवारं धन्यवादं स्वीकृत्य द्वाभ्यां श्लोकाभ्यां सत्रमिदम् अस्माभिः भगवच्चरणयोः समर्प्यते। धर्मस्य विजयो भूयाद् धर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। ओम।